Narayaniyam, Dashakam 2. All the shlokas in Dashakam 2 will be chanted in Vritam Sardula Vikrititam. Shloka 1. Krishna, I always meditate on you on your Vaikuntha form, crown brighter than sun, Surya Sparti Kiritam, long tilaka, urdhva tilaka, merciful flowy eyes, Karunyakula netram, shiny and beautiful smiling, pretty nose, Kaustubham gem in the neck, and golden beads garlands. Let's chant the first shloka. सूर्यस्पर्धिकिरीटम् ऊर्ध्वतिलक प्रोद्भासि पालान्तरम् कारुण्याकुलनेत्रम् आर्द्रहसितोल्लासम् सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगम् कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे सूर्यस्पर्धिकिरीटम् ऊर्ध्वतिलक प्रोद्भासि पालान्तरम् कारुण्याकुलनेत्रम् आर्द्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगम् कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे. Shloka 2. Your form is beyond description, Krishna. 4 arms wearing gem-studded armlets, bangles, bracelets and rings in your beautiful tiny fingers. Holding mace, conch, wheel and lotus flowers, bedecked with yellow silk, gem-studded waist belt, your holy feet shining like a pure lotus flower, which can destroy all sorrows, Krishna. Keyurangada kankanotama maha ratnanguliyankita श्रीमद्बाहुचतुष्क संगदगदा शङ्कारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्छितलसत् पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छितम् केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्क संगदगदा शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्छितलसत् पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम्. Shloka 3. Appa Guruvayurappa, who in this world would not be enchanted by your form, which is holiest than 3 worlds, most attractive, best shining, sweetest, prettiest and wonderful. यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्ति
निधानतोऽपि मधुरम् माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरम् त्वद्रूपम् आश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकम् पुष्णाति विष्णो विभो यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपम् आश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकम् पुष्णाति विष्णो विभो. Shloka 4. Krishna, after reaching you in your form of Krishna, the goddess of wealth became more attached to you due to deep, strong, stable love towards your pretty form. She could not stay permanently due to her love towards you. So she got a bad name as unstable one. तत्तादृङ् मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याबत कष्टम् अच्युत विभो त्वद्रूपमानोज्ञग प्रेमस्थैर्य मयात् अचापलबलात् चापल्यवार्तोद्भूत् तत्तादृङ् मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याबत कष्टम् अच्युत विभो त्वद्रूपमानोज्ञक प्रेमस्थैर्य मयात् अचापलबलात् चापल्यवातोदभूत्. Shloka 5. Narayana, I have another reason for Goddess Mahalakshmi not staying with others, because she got attached to your pretty form. She stays permanently to whom the devotees always meditate and blissfully sing glory on you and always do your smarana, Krishna. लक्ष्मीस्तावकरामणीयकहृदयैर्वेयं परेष्वस्थिरेति अस्मिन् अन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वद्ध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयिता प्रस्तावदत्तादरा लक्ष्मीस्तावकरामणीयकहृदयैर्वेयं परेष्वस्थिरेति अस्मिन् अन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वद्ध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयिता
प्रस्तावदत्तादरा. Shloka 6. O Lakshmipati Krishna, the description of your divine, beautiful form is like nectar to the ears and minds of devotees, drenching their bodies in ecstasy and taking them to the extreme of bliss. एवं भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनम् त्वद्रूपं परचित्रसायनमयम् चेतोहरं शृण्वताम्. सद्य प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैर् आनन्दमूर्च्छोद्भवैः. एवं भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनम् त्वद्रूपं परचित्रसायनमयम् चेतोहरं शृण्वताम्. सद्य प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैर् आनन्दमूर्च्छोद्भवैः. Shloka 7. Krishna, Bhakti Yoga is the path of devotion recommended by great sages as far as superior than Karma Yoga and Jnana Yoga in the quest of salvation. And salvation can be attained effortlessly through intense love on you, Krishna, and bhakti on you. एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयात् भृशोत्तमतरो योगीश्वरैर्गीयते. सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभ. एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयात् भृशोत्तमतरो योगीश्वरैर्गीयते. सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभ. Shloka 8. O Vasudeva, Karma Yoga yields result in distant future and Jnana Yoga extremely difficult beyond that. But devotion to you and loving you is very sweet and satisfying to attain you. निष्कामं नियतस्वधर्मचरणं यत्कर्म योगाभिधम् तद्दूरेत्यफलं यदोपनिषद ज्ञानोपलभ्यं पुनः. तत्त्वव्यक्ततया सुदुर्गमतरम् चित्तस्य तस्मात् विभो त्वत्प्रेमात्मक भक्तिरेव सततम् स्वादीयसी श्रेयसी.
निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभिधम् तद्दूरेत्यफलं यदोपनिषद ज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसि श्रेयसी. Shloka 9. Hey Krishna, Janardana, what is the use of karma yoga, which is very exhausting, which leads us to jnana or bhakti, after our mind has cleansed from impurities? Why struggling and getting troubled with intellectual exercises without mind getting concentration, meditating on concept of Brahman and passing through cycle of rebirth and reaching you after so many janmas? Why all this, Krishna? अत्यायासकराणि कर्मपटलान् आचर्य निर्यन्मलाः बोधे भक्तिपतेऽथ वाप्युचितताम् आयान्ति किं तावता क्लिष्ट्वा तर्कपथे परं तव वपुर्बृंहाख्यमन्ये पुनः चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः अत्यायासकराणि कर्मपटलान् आचर्य निर्यन्मलाः बोधे भक्तिपतेऽथ वाप्युचितताम् आयान्ति किं तावता क्लिष्ट्वा तर्कपथे परं तव वपुर्बृंहाख्यमन्ये पुनः चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः. Shloka 10. Hare Krishna, Bhakti is the most superior path to merge with you, leads us to the state of pure divinity without delay. I pray to you, Krishna, make my mind speedily to melt with wonderful love towards you. Tvat bhaktistu katha rasamrita jhari nirmajjanena swayam सिद्ध्यन्ति विमल प्रबोध पदवीम् अक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पद प्रेम प्रौढि रसार्द्रता धृततरम् वातालयाधीश्वर त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पद प्रेम प्रौढि रसार्द्रता धृततरम् वातालयाधीश्वर. सर्वत्र गोविन्द नाम संकीर्तनम् गोविन्द गोविन्द. I request you to subscribe to Veda Janani and hit a like and share with your family and friends.